श्रीगुरुभ्यो नमः। अथ श्रीरामचारित्रमञ्जरी। श्रीमान् विष्णुप्रजातो दशरथनृपते रामनामाथनीतो विश्वामित्रेण मन्त्रा हृदनुजसहित स्ताटकां घातकोऽस्त्रं ब्रह्माद्यं प्राप्य हत्वा निशिचरनिकरं यज्ञपालो विमोच्य हल्याशापञ्च भुङ्क्त्वा शिवधनुरुपयन् जानकीं न प्रसीदेत्। आयन्द्रामस्य भार्यो ध्वनिनिजसहजैः भार्गवेश्वासरोपात् तद्गं हत्वा सुरारिं पुरगौतनुत स्थापसैर्भूपपृष्ठैः। कल्याणानन्दधर्मो अगुणलवरहितः प्राणिनाम् अन्तरात्मे त्याद्युक्तश्चाभिषेके पुरजनमहितो मह्यतामेव चोभिः। कैकेयी प्रीतिहेतोः ससहज नृपजो वल्कलीयानरण्यं गङ्गातारीगुहार्च्यः कृतरुचिरजटो गीष्पते पुत्रमान्यः। तीर्त्वा कृष्णां प्रयातो वतु निजममलं चित्रकूटं प्रपन्नं स्वाम्बाभिर्भ्रातरं तं श्रुतजनकगतिः सान्त्वयन् युक्ततीर्थः। दत्त्वास्मै पादुके स्वे क्षितिभरणकृतौ प्रेष्यतं काकनेत्रं व्यस्याराज्योत्रिनाम्ना वनमथ समितो दण्डकं तापसेष्टम् कुर्वन् हत्वा विराधं खलकुलदमनं याचितस्तापसाग्र्यैः। तेषां दत्त्वा भयं स्वान् असि धनुरिषुधि यानगस्त्यात्सपायात्। आसीनः पञ्चवट्याम् अकुरुत विकृतां राक्षसीं योद्विसप्त क्रव्यादानप्यनेकान् अथ खरमवधीत् दूषणं च त्रिशीर्षम्। मारीचं मार्गरूपं दशवदनहृताम् आकृतिं भूमिजाया अन्विष्यन्नार्तगृध्रं स्वगतिमथनयन् मामवेद्घ्नन्कबन्धम्। पम्पातीरं स गच्छन् इह कृतवसते भक्तितुष्टः शबर्यै दत्त्वा मुक्तिं प्रकुर्वन् हनुमत उदितं प्राप्तसुग्रीवसख्यः। सप्त छित्त्वा ततालान् विधिवरबलिनो वालिभिः सूर्यसूनुं कुर्वाणो राज्यपालं समवतु निवसन् माल्यवत्कन्दरेऽसौ। नीत्वा मासान् कपीशान् इह दशहरितः प्रेष्यसीतां विचित्य यातः श्रीमद्हनुमद् गिरमथ समनु श्रुत्य गच्छन् कपीन्द्रैः। सुग्रीवाद्यैरसङ्ख्यैः दशमुखसहजं
मानयन्नब्धिवाचा दैत्यघ्नः सेतुकारी रिपुपुररुदवे वानरैर्वैरिघाती भग्नं कृत्वा दशास्यं गुरुतरवपुषं कुम्भकर्णं निगृह्य प्रध्वस्ताशेषनागं पदकमलनतं तर्क्ष्यमानन्द्य रामः सर्वानुज्जीवयन्तं गिरिधरमनघ श्राञ्जनेयं कपीन्स्वान् विज्ञानास्त्रेण रक्षन् समवतु दमयन् लक्ष्मणाच्छक्रशत्रुं क्रव्यादान्नसङ्ख्यान् अपि दशवदनं ब्रह्मपूर्वैः सुरेशैः पुष्पैराकीर्यमाणो हुतवः विमला आप्यसीतां विधाय रक्षोनाथं स्वभक्तं स्वपुरमथ गत पुष्पकस्थः समस्तैः साम्राज्ये चाभिषिक्तो निजजनमखिलं मानयन्मे गतिः स्यात् रक्षन् क्षोणीं समृद्धां नुतौत मुनिभिर्मानयन् वायुसूनुं प्रेष्यादित्यात्मजादीन् व्यतनुत भरतं यौवराज्येऽनुमान्या कार्ये सौमित्रिमार्थ श्वकदितकृदली घ्नोथ शत्रुघ्नतो यो हत्वा सौ दुष्टशूद्रं द्विजसुतगुबवे कुम्भजान्मालभारी यज्ञं तन्वं श्रीकोटीन् व्यदुदत भरतात् योऽसुरान् ईशवाक्यात् यास्यन् धामात्रिपुत्रं भुजिमथ सनयन् नात्मसूनुस्वराज्ये कृत्वा श्रीहनुमत् धृतविमलचल चामरच्छत्रशोभी ब्रह्माद्यै स्तूयमानो निजपुरविलसत् पादपद्मोऽवतान्मा इति श्रीरामचारित्र्यमञ्जरी लेशतः कृता राघवेन्द्रेण यतिना भूयात् रामप्रसाददा।